एष रेडियो नेपालः सम्प्रति समाचारः श्रूयन्ताम् प्रवाचकः उपेन्द्र दाहालः। कोशी प्रदेश सर्वकारस्य मुख्यमन्त्री केदार कार्की परेद्यु कार्तिकस्य प्रथमे दिवसे बुधवासरे विश्वासस्य मतं गृहीता। संविधानस्य 68अधिक-शततम्याः धारायाः पञ्चमोपधारायाः अनुसारेण नियुक्तो मुख्यमन्त्री कार्की 68अधिक-शततम्याः धारायाः चतुर्थोपधारायाः अनुसारेण विश्वासस्य मतं ग्रहीतुं प्रदेशसभायां प्रस्तावं पञ्जीकारितवान् अस्तीति प्रदेशसभायाः सचिवः गोपाल प्रसाद पराजुली अज्ञापयत्। अत्रान्तरे प्रदेशसभा सचिवालयेन कोशी प्रदेशसभायाः उपवेशः आहुतो वर्तते। सचिवालयेन ह्यः सूचनां प्रकाश्य कार्तिकस्य प्रथमे दिवसे पूर्वाह्नस्य 11:15 उपवेशः आहुतोस्तीति हेतोः प्रदेशसभा सदस्याः उपवेशे उपस्थित्यै सूचिताः वर्तन्ते। प्रधानमन्त्री पुष्पकमलदास प्रचण्डः भाषते राष्ट्रिय हिताय समृद्धये अर्थतन्त्रस्य उचित दिशं प्रत्यानयनस्य पक्षे च सर्वकारः कार्याणि कुर्वाणो वर्तते। धनगढ़ी स्थाने गतदिने समाजवादी संयुतेः सन्देशसभां सम्बोधयन् प्रधानमन्त्री प्रचण्डः अवोचत् भ्रष्टाचारस्य नियन्त्रणाय प्राथमिकतां दत्त्वा सर्वकारः अग्रे वर्धमानो वर्तते। असौ चतुर्दलीया संयुतिः परिवर्तनस्य संरक्षण पुरस्सरं समाजवादी आन्दोलनं नवीन शिरया अग्रे वर्धापयिष्यते इति विश्वासम् अभिव्यनक्। प्रधानमन्त्री प्रचण्ड भूकम्पेन प्रभावितानां परिवाराणां कृते सहायता उद्घुष्टा। इस्राएल देशात् नेपाली विद्यार्थिनः स्वदेशम् आनीताः। सुशासनस्य सामाजिक न्यायस्य च पक्षे सर्वकारेण शोभन कार्याणि विहितानि सन्तीति च अज्ञापयत्। प्रधानमन्त्री प्रचण्डः सत्ता घटबन्धनस्य भञ्जनस्य प्रयासः जायमानोऽस्तीति चर्चयन् अब्रवीत् घटबन्धनं 5 वर्षाणि दृढं स्थास्यति। प्रधानमन्त्री प्रचण्डः संघीयतायाः संस्थागतीकरणाय महत्वपूर्णं सर्वकारीय सेवाधिनियमं मन्त्रिपरिषदा निर्णीय सदनं नेतुं पूर्वकार्यं विधीयमानम् अस्तीति असूचयत्। असौ अगदत् गेटा चिकित्सा महाविद्यालयस्य दोधारा चाँदनी शुष्क परिवहन यान विश्रान्ति स्थलस्य पञ्चेश्वर जलविद्युत परियोजनायाश्च निर्माणस्य कार्याणि अग्रे प्रवर्धन्ते। कार्यक्रमे नेकपा एकीकृत समाजवादी दलस्य अध्यक्ष माधव कुमार नेपालः वर्तमान सत्ता 5 वर्षाणि चलिष्यतीति चर्चयन् अकथयत् विपन्नता वृत्तिहीनतयोः समाधानस्य दिशि सर्वकारेण अग्रे वर्धितव्यम्। जनता समाजवादी दलस्य अध्यक्ष उपेन्द्र यादवः अगदत् संघीय लोकतान्त्रिक गणतन्त्रस्य समापनाय खेलः जायमानो वर्तते। नेपाल कम्युनिस्ट पार्टीति दलस्य महासचिवः नेत्रविक्रमचन्द्र विप्लवः अवदत् राष्ट्राय समाधान प्रदायिनी समाजवादी संयुतिः एव वर्तते। उपप्रधान गृहमन्त्री नारायण काजी श्रेष्ठ वदति राष्ट्रिय समृद्धये समुन्नते सुशासनाय च आन्तर सुरक्षा सुदृढीकर्तव्या। 68तम प्रहरी दिवसस्य अवसरे ह्यः प्रहरी प्रधान कार्यालये आयोजिते कार्यक्रमे गृहमन्त्री श्रेष्ठ राष्ट्रिय आन्तर सुरक्षा व्यवस्थायाः मेरुदण्डस्य रूपेण स्थितस्य नेपाल प्रहरिणः भूमिकया कर्तव्यबोधेन च समग्र राष्ट्रिय समृद्धेः विदेह शासनस्य सुशासनस्य च पूर्णानुभूति कर्तुं शक्तास्ति। अत्रान्तरे बेल्ट एण्ड रोड मञ्चस्य अन्तर्राष्ट्रिय सहयोग कार्यक्रमे सहभागितायै उपप्रधान गृहमन्त्रिणः नारायण काजी श्रेष्ठस्य नेतृत्वस्य प्रतिनिधिमण्डलं ह्यः चीनस्य राजधान्यै बेइजिङ नगराय प्रस्थितमस्ति। परराष्ट्रमन्त्री एनपी साउद कथयति इजरायल देशस्थानां नेपालीनाम् उद्धाराय नेपाल सर्वकारः संलग्नो वर्तते। काष्ठमण्डपवर्तिना सुदूरपश्चिम प्रादेशिक पत्रकार समाजेन ह्यः काष्ठमण्डपे आयोजिते विजयादशमी यमपञ्चक छठ नेपाल संवत्सराणाम् उपलक्ष्ये शुभकामनायाः आदान प्रदानात्मके मेलने च कार्यक्रमे मन्त्री साउद इजरायल देशे हमास समूहेन मारितानां पञ्चानां नेपालीनां शवानां
प्रमाणीकरणस्य कार्यं प्रारब्धमस्ति। प्रमाणीकरणस्य अनुपदमेव ते सभाः नेपालम् आनेष्यन्ते इति च असूचयत्। हमास समूहेन बन्दीकृत्य विलोपितस्य विपिन जोशिनः अन्वेषणाय सर्वकारस्य पक्षतः सर्वविध प्रयासाः विहिताः सन्ति। अन्तर्राष्ट्रिय मानवाधिकारवादी संघ संस्थाश्च एतदर्थम् अनुरुद्धाः वर्तन्ते इति च समस्पष्टयत्। तत्र स्थिताः अतिरिक्ताः नेपाली विद्यार्थिनश्च ऑनलाइन प्रणाल्याः माध्यमेन सम्पर्के आगम्यमानाः सन्तीत्यतः आवश्यकं सदै यस्मिन् कस्मिंश्चिदपि समये तान् नेपालम् आनेतुं सर्वकारः तत्परोऽस्तीति च परराष्ट्रमन्त्री साउद प्रावोचत्। उपप्रधान रक्षा मन्त्री पूर्णबहादुर खड्का ब्रवीति सर्वकारेण संचार स्वतन्त्रतायै उच्चैः महत्वं प्रदत्तं वर्तते। नेपाल पत्रकार महासंघेन राजनीति शास्त्र अध्ययन संघेन नेपाल दूरसञ्चार प्राधिकरणेन च संयुक्त रूपेण काष्ठमण्डपे आयोजिते कार्यक्रमे उपप्रधानमन्त्री खड्का नेपालस्य संविधानस्य प्रस्तावनायां पूर्ण संचार स्वतन्त्रतायाः उल्लेखनस्य मौलिकाधिकारस्य रूपेण संचार सूचनायाः अधिकारस्य प्राथमिकतया व्यवस्थायाश्च कारणेन राज्येन संचार स्वतन्त्रतायै उच्चैः महत्वं प्रदत्तमस्तीति उदैरयत्। संचार सूचना प्रविधि मन्त्री रेखा शर्मा दाङ जनपदे विधीयमानानि विकास निर्माणयो कार्याणि केनापि व्याजेन नावरुद्धुं निर्दिशति। दाङ जनपदीयानां सर्वकारीय कार्यालयानां प्रमुखैः सह पूर्वेद्युः सम्पन्ने मेलन कार्यक्रमे मन्त्री शर्मा निर्मीयमाणानां विकास कार्याणां प्रगतेर्विषये कार्यालय प्रमुखेभ्य अजानात्। मन्त्री शर्मा सर्वकारेण विनियुक्त वित्तानि कार्याणि तत्कालम् अग्रे वर्धयितुं जायमानानि विकास निर्माणयोः कार्याणि केनापि व्याजेन नावरुद्धुम् एतेषां कार्याणां निर्धारितायाः समयसीमायाः अभ्यन्तरे निर्माण सम्पादनाय सहयोक्तुं सहजीकरणं कर्तुं च कार्यालय प्रमुखान् निरदिशत्। आविश्वं प्रस्थितानाम् आवासीयेतर नेपालीनाम् एकादशम् अन्तर्राष्ट्रिय महाधिवेशनम् अद्य काठमाण्डपे प्रारभमाणं वर्तते। नेपालीनां कृते नेपालिनः ज्ञानं रूपान्तरणं च समृद्धये आधारः इति समाघोषेण प्रारभमाणाय एकादशान्तर्राष्ट्रिय महाधिवेशनाय आवश्यकाः सर्वे प्रतिनिधयः प्रत्याशिनश्च काठमाण्डपं सम्प्राप्ताः। पूर्वकार्यं च प्रपूरितमिति आवासीयेतर नेपाली संघेन ह्यः काठमाण्डपे आयोजिते पत्रकार सम्मेलने ज्ञापितम्। नेपाल सर्वकारस्य नेपालोद्योग परिसंघस्य नेपालोद्योग वाणिज्य महासंघस्य आवासीयेतर नेपाली संघस्य च संयुक्तायोजनायां सम्पद्यमानस्य महाधिवेशनस्य उद्घाटनम् अद्य राष्ट्रपतिः रामचन्द्र पौडेलः विदधानो वर्तते। संसारस्य यस्मिन् कस्मिन्नपि स्थाने उषित्वा सहजतया मतदाने भागो ग्रहीतुं शक्यते इति व्यवस्थितम् अस्तीति संघोषौ सूचयति। नेकपा एमाले दलस्य पोलिट ब्यूरो सदस्य पूर्व संचार सूचना प्रविधि मन्त्री च गोकुल बास्कोटा राष्ट्रिय संचार माध्यमाः राष्ट्रस्य सुरक्षा माध्यमाः सन्तीत्यतः संचार माध्यमानां विकासाय राज्येन विशेषेण ध्यानं प्रदातव्यमिति वदति। कर्मचारी यूनियन संगठनस्य रेडियो नेपाल शाखया विजयादशम्याः अवसरे ह्यः सिंहप्रासादे आयोजिते शुभकामनायाः आदान प्रदान कार्यक्रमे पूर्व मन्त्री बास्कोटा सर्वकारीय संचार माध्यमानां दायित्वम् आयार्जनस्य अपेक्षयापि नागरिकेभ्यः संसूचनम् अस्तीत्यतः रेडियो नेपालस्य नेपाल टेलिभिजन संस्थायाश्च सार्वजनिक प्रसारण संस्थायाः रूपेण रूपान्तरणस्य समये राज्येन अन्यैः अस्यै स्वायत्ततां प्रदाय आर्थिक दायित्वस्य सर्वकारेण निर्वहणत्वेन अधिनियमः निर्मातव्यः इति बलं प्रादात्। सांसदः बास्कोटा संकटस्य समयेपि राष्ट्रिय प्रसारणस्य दायित्वं निर्वाहकस्य रेडियो नेपालस्य इतिहासः भविष्यञ्च सुदृढेस्त इति चर्चयन् राज्येन अस्य विकासाय व्यवस्थापनाय च ध्यानं प्रदेयम् इति प्रावोचत्। कार्यक्रमे रेडियो नेपालस्य कार्यकारी निर्देशकः बुद्धिबहादुर केसी भौगोलिक विकटतायाः जनसंख्यायाश्च अनुसारेण रेडियो नेपालस्य प्रसारणस्य सर्वत्र सहजतया प्राप्तित्वेन आवश्यक कार्याणि जायमानानि सन्तीति असूचयत्। नेपालीनां महत्पर्व विजयादशमीं समायोजयितुं दिनत्रये लक्ष्यं 50,000 च यात्रिणः काठमाण्डपोपत्यकातः निष्क्रान्ताः सन्ति इति समाचाराः।